इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः गणेश हेगडे। अथ वार्ताः। संसदः उभयोः सदनयोः कार्यान्वयनं ह्यः दिवसावधये स्थगितम् अभवत्। झारखण्ड मुक्तिमोर्चा दलस्य वरिष्ठ नेत्रे वर्तमान सांसदाय शिबू सोरेनाय श्रद्धाञ्जलि प्रदानानन्तरं राज्यसभा स्थगिनीकृता, यस्य ह्यः नवदिल्ल्यां निधनम् अभवत्। अपरत्र च बिहारे विशेष गहन पुनरीक्षणाभ्यासम् अवलम्ब्य विपक्षस्य विरोधकारणेन लोकसभायाः कार्यजातमपि बाधितम् अभवत्। ह्यः अपराह्ने 2 वादने पूर्वस्थगनस्य पश्चात् यदा लोकसभायाः कार्यजातम् आरब्धम् तदा विपक्षी सांसदानां विरोधे रोषं प्रकटयन् संसदीय कार्यमन्त्री श्री किरेन रिजिजुः प्रोक्तवान् यत् कार्यमन्त्रणा समितेः उपवेशने ऐषमः राष्ट्रिय खेल प्रशासन विधेयके, राष्ट्रिय डोपिंग रोधी संशोधन विधेयके च चर्चा विधानस्य निर्णयः अभिस्वीकृतः आसीत्। राज्यसभायाः उपसभापतिः हरिवंशः उक्तवान् यत् शिबू सोरेनः एकः वरिष्ठः प्रतिष्ठितश्च आदिवासी नेता आसीत्, येन आदिवासी समुदायस्य अधिकाररक्षार्थं तेषाम् उत्थानार्थं च आन्दोलने प्रमुख भूमिका निर्व्यूढा आसीत्। मुझे गहरे दुख के साथ यह सूचित करना है कि आज 4 अगस्त 2025 को इस सदन के मौजूदा सदस्य श्री शिबू सोरेन जी का निधन हो गया। झारखंड राज्य की स्थापना के आंदोलन में उनकी महत्वपूर्ण भूमिका रही। वे इस नवगठित राज्य के सबसे सम्मानित नेताओं में से एक बने। उन्होंने आजीवन वंचितों के अधिकारों और कल्याण के लिए समर्पित भाव से काम किया। उनके निधन से देश ने एक अनुभवी सांसद, आदिवासी अधिकारों के प्रबल पैरोकार और एक अत्यंत सम्मानित जनप्रतिनिधि को खो दिया है। प्रधानमंत्री श्री नरेन्द्र मोदी इत्यस्य प्रमुख परिकल्पना परीक्षा पे चर्चा इत्यस्मिन् कार्यक्रमे एकमास अवधौ नागरिक संगति पटले सर्वाधिकं जनानां पञ्जीकरणस्य कृते गिनीस् वर्ल्ड रेकॉर्ड इति सम्मानं प्रदत्तमस्ति। एषा मान्यता माईगोव पटले आयोजितस्य कार्यक्रमस्य 8म संस्करणस्य कालखण्डे 53 लक्षोत्तर 3 कोटि जनानां पञ्जीकरणं कृत्वा प्राप्तस्य उपलब्धेः प्रमाणमस्ति। ह्यः नवदिल्लीनगरे आयोजिते समारोहे आधिकारिकं गिनीस् वर्ल्ड रेकॉर्ड प्रमाणपत्रम् औपचारिकरूपेण प्रदत्तम्। अमेरिकया यूरोपीय संघेन च यूक्रेन संघर्षस्य अनन्तरं रूस देशात् तैलस्य आयातस्य कारणेन भारतं यत् लक्ष्यीक्रियते तदकारणम् अपि च अन्याय्यम् इति विदेश मन्त्रालयेन स्पष्टीकृतम्। एकस्मिन् वक्तव्ये मन्त्रालयेन प्रतिपादितं यत् कस्याश्चिदपि प्रमुख अर्थव्यवस्थायाः इव भारतम् अपि स्वस्य राष्ट्रहितस्य आर्थिक सुरक्षायाः च रक्षणार्थं सर्वाणि आवश्यकानि उपायानि करिष्यति। अद्य नवदिल्ल्यां प्रधानमन्त्री श्री नरेन्द्र मोदिनः अथ फिलीपीन्स् देशस्य राष्ट्रपतिः फर्डिनैण्ड आर मार्कोस जूनियर इत्यस्य च मध्ये उच्चस्तरीया प्रतिनिधिमण्डलसंगोष्ठी समायोजिता वर्तते। अवधेयमस्ति यत् श्री मार्कोसः भारतस्य 5 दिवसीय राजकीय यात्रायां वर्तते। फिलीपीन्सस्य राष्ट्रपतेः पदभारग्रहणस्य अनन्तरं राष्ट्रपति मार्कोसस्य एषा प्रथमा भारतयात्रा वर्तते। अस्याः यात्रायाः अवसरे राष्ट्रपतिः मार्कोसः राष्ट्रपतिं द्रौपदी मुर्मू वर्याम् अपि सम्मिल्य सम्भाषणं करिष्यति। विदेशमन्त्री डॉ एस जयशंकरः विश्वासं प्रकटितवान् यत् द्वयोः नेत्रयोः मध्ये सम्भाव्यमाना वार्ता द्वयोः देशयोः मध्ये द्विपक्षीय सम्बन्धान् दृढयति। अत्रान्तरे एकस्मिन् वक्तव्ये फिलीपीन्सस्य राष्ट्रपतिः भारतम् एकं महत्वपूर्ण मित्रराष्ट्रं प्रत्यपादयत्। श्री मार्कोसः अस्मिन् विषये बलं प्रदत्तवान् यत् सामयिक लोकतान्त्रिक मूल्यानि, सामुद्रिकं हितं, क्षेत्रीय शान्तिः भारतेन सह गहनः, व्यापकः, सार्थकश्च द्विपक्षीय सहयोगः अपेक्षते इति। क्रिकेट क्रीडायां भारतेन ह्यः टेस्ट इति क्रिकेट निकष स्पर्धायाः अन्त्यचक्रे 6 धावनाङ्कैः रोमाञ्चकः विजयः प्राप्तः इति वार्ताः।